सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकेसरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सप्तमः श्लोकः। तस्याथ सर्गरसिकस्य मरीचिरत्रिरङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अंगादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। पदच्छेदः। तस्य अथ सर्गरसिकस्य मरीचिः अत्रिः तत्र अंगिराः क्रतुमुनिः पुलः पुलस्त्यः अंगात् अजायत भृगुः च वसिष्ठदक्षौ श्रीनारदः च भगवन् भवदङ्घ्रिदासः। अन्वयः। अथ तत्र सर्गरसिकस्य तस्य अंगात् मरीचिः अत्रिः अंगिराः क्रतुमुनिः पुलः पुलस्त्यः भृगुः च अजायत वसिष्ठदक्षौ अजायेत भवदङ्घ्रिदासः श्रीनारदः च अजायत। अथ पुनः ब्रह्मणः सृष्टिं वर्णयति। रुद्रस्य प्रादुर्भावम् उपवर्ण्य अनन्तरं मरीच्यादीनाम् उत्पत्तिम् आह। अथ रुद्राय ब्रह्मणः तपश्चरणस्य आदेशानन्तरं रुद्रस्य तपोवनप्रवेशानन्तरं तत्र तस्मिन् अवसरे सर्गरसिकस्य तस्य सर्गे सृष्टिकर्मणि रसिकस्य साभिलाषस्य रसः अस्य अस्तीति रसिकः सर्गे रसिकस्य सृष्टिकर्मणि तत्परस्य तस्य ब्रह्मणः कथं स्रक्ष्यामि इति चिन्तयतः तस्य अंगात् शरीरात् ब्रह्मणः शरीरात् मरीचिः अत्रिः अंगिराः क्रतुमुनिः पुलः पुलस्त्यः भृगुश्च। क्रतुमुनिः इत्यत्र यत् मुनिपदं तत् मध्यमणिन्यायेन पूर्वत्र परत्र च इत्येवं सर्वत्र अन्वेति। मरीचिः अत्रिः अंगिराः क्रतुमुनिः पुलः पुलस्त्यः भृगुश्च अजायत जातः। मरीच्यादयः पुत्राः अजायन्त। जनी प्रादुर्भावे इत्यस्मात् लङ्लकारे आत्मनेपदे प्रथमपुरुषे एकवचनं। वसिष्ठदक्षौ च वसिष्ठश्च दक्षश्च वसिष्ठदक्षौ च अजायेताम्। हे भगवन्, हे षडैश्वर्य संपन्न भवदङ्घ्रिदासः श्रीनारदश्च अजायत। भवदङ्घ्रिदासः भवतः अङ्घ्रेः श्रीपादाब्जयोः दासः पादारविन्दशुश्रूषणपरः भगवतः दासः अहमिति अभिमन्यमानः सदा भगवतः विष्णोः चरणारविन्दसेवानिरतः श्रीनारदश्च। श्रीनारदे भवदङ्घ्रिदासः इति वैशिष्ट्यात् पार्थक्येन उपादानं। भवदङ्घ्रिदासः इत्यस्मात् श्रीनारदस्य नाम पृथक् आह। श्रीनारदश्च अजायत। रुद्राय ब्रह्मणः तपश्चरणाय आदेशानन्तरं तदा सृष्टिकर्मणि आमग्नस्य तस्य ब्रह्मणः मनसः मरीचिः अजायत। अत्रिः नेत्रात् अंगिराः मुखात् क्रतुमुनिः करात् पुलः नाभेः पुलस्त्यः कर्णतः भृगुः त्वचः वसिष्ठः प्राणात् दक्षः अंगुष्ठात् श्रीनारदस्तु उत्संगात् जज्ञे इति विवेकः। भागवते तृतीये स्कन्धे 12 अध्याये श्लोकोऽस्ति। अथाभिध्यायतः सर्गं दशपुत्राः प्रजज्ञिरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः मरीच्यत्र्याङ्गिरसो पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः उत्संगात् नारदो जज्ञे दक्षो अंगुष्टात् स्वयंभुवः प्राणात् वसिष्ठः संजातो भृगुस्त्वचि करात् क्रतुः पुलहो नाभितो जज्ञे पुलस्त्यः कर्णयोर्ऋषिः
अङ्गिरा मुखतो अक्ष्णोरत्रिर्मरीचिर्मनसोऽभवत्। तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तत्र अङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।